कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन् नूतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ ॐ भद्रं कर्णेभिश्रुणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं
गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ भद्रं कर्णेभिश्वनुयाम देवाः भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टो वागुंसस्तनूभिः व्यशेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुदचद्विपदाम् निष्क्रीतोऽयं यज्ञियं भागमेतुराय स्पोषाय जमानस्य सन्तु। ओमधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। ओमाप्याय स्वसमेतु ते विश्वतः सोमवृष्णियं भवावाजस्य संगते अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निञ्च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन्। ओमधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः। ओम् अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुंसि जिन्वति स्योना पृथिवी भवानृक्षरा निवेशनि यच्छा नः शर्म सप्रथाः क्षेत्रस्य पतिना वयगुंहितेनेव जयामसि गामश्वं पोषयित्मासनो मृडातीदृशे। ओमधिदेवता प्रत्यधिदेवता सहिताय अङ्गारकाय नमः। ॐ उद्बुद्ध्य स्वाग्ने प्रतिजाग्रहे नमिष्टा पूर्ते सगुं सृजेथामयं च पुनः कृण्वग्स्त्वापितरयुवानमन्वातागुंसि त्वयि तन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे
विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्ण्यत्रे स्थो विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ॐ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्च वसर्थ प्रजात तदस्मासु द्रविणं देहि चित्रम् इन्द्रमरुत्वयिह पाहि सोमय यथा शार्याते अपि भस्सुतस्य तव प्रणीति तव शूरशर्मन्नाविवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्टा सतश्च योनिमसतश्च विवह ॐ अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ प्रवः शुक्राय भानवे भरद्वगुं हव्यं मतिं चाग्नये सुपूतं यो दैर्यानि मानुषा जनूगुंषि अन्तर्विश्वानि विद्मनाजिगाति इन्द्राणी मासु नारिषु सुपत्नीमहमश्रवम् न ह्यस्या अपरञ्च न जरसामरते पतिः इन्द्रं वो विश्वतस्परिह वामहे जनेभ्यः अस्माकमस्तु केवलः ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवी रविष्टय आपो भवन्तु पीतये शय्यो रविस्रवन्तु नः प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गस्याम पतयोरयीणाम् इमय्यमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्राः कविशस्तावहन्त्वेन राजन् हविषामादयस्व ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूती सदा वृधः सखा कयाशचेष्टया वृता आयङ्गौः पृश्निरक्रमीदसनन्मातरं पुनः पितरं च प्रयन्सुवः यत्ते देवी निरृतिराबबन्धदामग्रीवास्वविचर्त्यम् इदं ते तद्विश्याम्यायुषो न मध्यादथा जीवः पितुमध्ये प्रमुक्तः ॐ अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः ॐ केतुं कृण्वन्न केतवेपेशो मर्या अपेशसे समुषद्भिरजायथाः ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणाम् श्येनो गृध्रा नागस्वदितिर्वना नागुं सोमः पवित्रमत्येतिरे भन्न सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रतामं वयोधां चन्द्रं रयिं पूरुवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते युवस्व ॐ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः ॐ आदित्यादिनवग्रहदेवताभ्यो नमो नमः ॐ शान्ति शान्ति शान्तिः तेजोऽसि तत्ते प्रयच्छामि तेजस्वदस्तु मे मुखम् तेजस्वच्छिरो अस्तु मे तेजस्वान् विश्वतः प्रत्यङ् तेजसा सम्पिपृद्धिमा ओजोऽसि तत्ते प्रयच्छामि ओजस्वदस्तु मे मुखम् ओजस्वच्छिरो अस्तु मे
ओजस्वान् विश्वतः प्रत्यङ् ओजसा सम्पि पृद्धिमा पयोसि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वच्छिरो अस्तु मे पयस्वान् विश्वतः प्रत्यङ् पयसा सम्पि पृद्धिमा आयुरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्छिरो अस्तु मे आयुष्मान् विश्वतः प्रत्यङ् आयुषा सम्पि पृद्धिमा इममग्न आयुषे वर्चसे कृधि प्रियगुं रेतो वरुणसोमराजन् मातेवास्मादिते शर्म यच्छ विश्वे देवा जरदष्टिर्यथा सत् आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वातो मनोजवाः यतः क्षरन्ति सिन्धवः तासां त्वा सर्वासागुं रुचा अभिषिञ्चामि वर्चसा समुद्र इवासि गम्हना सोमैवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभुः अपायो द्रवणे रसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ऊर्मौ रसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्मामुष्यायणाय पुष्टै प्रजननाय गृह्णामि अपायो यज्ञियो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि ॐ शान्ति शान्ति शान्तिः संसमिद्युवसे वसे वृषन्नग्ने विश्वाण्यर्या इळस्पदे समिद्यसे स नो वसून्याभर सङ्गच्छध्वं संवदध्वं सं वो मनांसि जानताम् देवा भागयथा पूर्वे संजानाना उपासते समानो मन्त्रः समितिः समानी समानं मनसः चित्तमेषां समानं मन्त्रमभिमन्त्रयेव समानेन वो हविषा जुहोमि समानीव आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासति ॐ शान्ति शान्ति शान्तिः अत्रिणा त्वा क्रिमे हन्मि कण्वेन जमदग्निना विश्वावसोर्ब्रह्मणा हतः क्रिमीनागुं राजा अप्येषागुस्थपतिर्हतः अथो माताथो पिता अथो स्थूरा अथो क्षुद्राः अथो कृष्णा अथो श्वेताः अथो आशातिका हताः श्वेताभिः सह सर्वे हताः आहरावद्य श्रुतस्य हविषो यथा तत्सत्यं यदमुयमस्य जम्भयोः आदधामि तथा हि तत् खण् फन्रसि ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीमहिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति।
शांति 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 ही।